ॐ आपो वयं धर्मं विश्वा भूतान्यवप्राणावपविश्वापनमापों प्रथमाप सम्राडापविराड सर्वाधिपदेवता भोग्रापों गङ्गे चैव कृष्णे गोदावस्वते नर्मदे सिन्धु काव्ये जले करों श्रीमन्महागुरुताभ्यमहं कलशोदकेन पूजा प्रोक्षं देवुर्मं प्रोक्षम् आत्मं प्रोक्षं श्रीमन्महागुरुताभ्यो नमः। ॐ गणानां नमस्वं ईश्वराजमनां ब्रह्मणस्पदां आनशृण्वन्नोदविस्य साधनं श्रीमन्महागणाधिपतये नमः। ध्यायामि समर्पयामि आवाहयामि सुवर्पयामि पादयोः पादमर्पयामि असमर्पयामि मुखे समर्पयामि औपचारिकस्नानमर्पयामि स्नानान्तर्पयामि। ॐ श्रीमन्महागणाधिपतये वस्त्राद्य समर्पयामि यज्ञोपवीतार्थमर्पयामि गन्धद्वारान्तरादर्शामि च पुष्टान्तरिणेयं ईश्वरेकं सर्वभोगां प्रियस्यं श्रीमन्महागणाधिपतये श्रीगन्धान् धारयामि गन्धस्योपरलङ्करणार्थे समर्पयामि अथ पुष्पाक्षरेश पूजयामि। ॐ सुमुखाय नमः, ॐ एकदन्ताय नमः, ॐ कपिलाय नमः, ॐ गजकर्णिकाय नमः, ॐ लम्बोदराय नमः, ॐ विकटाय नमः, ॐ विषराजाय नमः, ॐ गणाधिपाय नमः, ॐ सोमकेतवे नमः, ॐ गणाध्यक्षाय नमः, ॐ पादचन्द्राय नमः, ॐ गजाननाय नमः, ॐ वक्रतुण्डाय नमः, ॐ शूर्पकर्णाय नमः, ॐ हेरम्बाय नमः,